अद्य रामस्य पात्रं निर्वहति भीमः। तथैव भीमेन सह नटन्ति चुटकी, राजू, जग्गू, कालिया। एतान् भवन्तः पश्यन्ति भिन्न भिन्न पात्रेषु। राजा दशरथः रामं राजानं कर्तुं चिन्तयन्नासीत्। कैकेयी आगता मुखे कोपं धृत्वा, महाराजा, स्मरति वा भवान् मह्यं दत्तवान् वरद्वयम्? अद्य पृच्छाम्यहं तद्वयम्। प्रथमवरं मम पुत्राय भरताय लभ्यते अयोध्या सिंहासनम्। भरतः प्राप्स्यति अयोध्यायाः महाराज सम्माननम्। तथैव द्वितीयवरं श्रीरामः 14 वर्षाणां वनवासं प्राप्नुयात्। एतदसम्भवमस्ति। भवता स्ववचनस्य पालनं करणीयं भवति। वचनं ददामि कैकेयी, भवत्याः द्वितीयवरमपि फलिष्यति। रामाय 14 वर्षाणां वनवासं मेलिष्यति। भवन्तौ द्वौ कुत्र गच्छतः? भवतः सह वनवासं स्वामिम्। आयान्तु। राज्यं सिंहासनं च त्यक्त्वा प्रस्थितः रामः सीता लक्ष्मणाभ्यां सह। अरण्ये एकं लघु कुटीरं निर्मितं रामलक्ष्मणाभ्यां। सीतया गृहं सज्जीकृतं तत् लघु कुटीरं कृतवती स्वर्गम्। मन्दं मन्दं कालः अगच्छत्। अरण्यमपि अयोध्यायाः अपेक्षया समीचीनमिव अभवत्। रावणस्य सोदरी शूर्पणखा, सा आसीत् राक्षसकुलस्य राजकुमारी। रामस्य रूपं दृष्ट्वा मोहिता सा सुन्दरवेषं धृत्वा तस्य पुरतः आगता। लङ्का नरेशस्य रावणस्य सोदरी शूर्पणखा। राजकुमारा, करोतु मया सह विवाहम्। क्षमां याचे देवी, अहं मम पत्नीं सीतां बहु प्रीणामि, किन्तु मम सोदरं लक्ष्मणं प्रष्टुं शक्नोति। तथापि भवती एक सुन्दर राजकुमारी रूपं धृत्वा आगतवती, परन्तु भवती तु एक राक्षसी अस्ति। अहं भवन्तौ द्वौ द्रक्ष्यामि। भवत्याः दर्शनानन्तरमहम् अवगतवती रामः मां किमर्थं नाङ्गीकरोतीति। अहं यदि त्वां नाशयामि तर्हि रामः माम् अवश्यं विवाहं करोति। त्यजतु सीता मातरम् अस्मिन् क्षणे, नो चेत् भवत्याः उपरि करोम्यहं बाणेन प्रहारम्। त्वं मां किमपि कर्तुं न शक्नोति। पुनः किमभवत्? लक्ष्मणः स्वधनुः उत्थापितवान्, शूर्पणखायाः उपरि बाणप्रहारं कृतवान्। शूर्पणखायाः स्वनासिका कर्णौ विनष्टौ। चीत्कारं कुर्वती धाविता सा स्वसोदरस्य समीपम्। भ्रातः, भ्रातः। सोदरी शूर्पणखा, रोदनस्य कारणं वद। कः भवत्याः एवं कृतवान्? तस्य नाम वा वदतु। भ्रातः खर, एतस्याः दुस्थित्याः लक्ष्मणः कारकः। सः सदा सर्वदा प्राप्नुयात् दण्डनम्। भवत्सु लक्ष्मणः का अस्ति? एषः लक्ष्मणः, अहम् एतस्य अग्रजः रामः। भवतः सोदरी मम पत्न्यै सीतायै हानिं कल्पयितुं प्रयत्नं कृतवती, तदा मम अनुजः तां रक्षितवान्। आक्रमणम्! खरः स्वखड्गम् उद्घाटितवान्, कूर्धितवान् लक्ष्मणस्य उपरि। अत्र खरस्य सैन्यं रामं स्वस्थाने एव स्थगितवत्। दृष्ट्वा शूर्पणखायाः दुष्कार्यं रामस्य आगतः क्रोधः। सर्वेपि खरस्य सैनिकाः वायौ निक्षिप्ताः भवन्। राक्षसी शूर्पणखा सीतायाः उपरि आयुधं क्षिप्तवती। प्रभुः रामः बाणं चालयित्वा आयुधं तदा नाशितवान्। एतद् दृष्ट्वा खरस्यापि बहु क्रोधः आगतः।
खड्गं सह लक्ष्मणं प्रति क्षिप्तवान्। रामः इत्योप्येकं बाणप्रहारं कृतवान्। बाणः करस्य शरीरम् अताडयत्। करः गत्वा वृक्षं लगितः। वृक्षः पतितः करस्य उपरि। शूर्पणखा अन्ये च राक्षसाः सर्वे झटिति पलायिताः। द्रक्ष्यामि सीता त्वाम्। राम अहं पुनः प्रत्यागमिष्यामि। एवं श्रीरामः पुनः प्राप्तवान् विजयम्। वदन्तु सर्वे श्रीरामचन्द्राय विजयोऽस्तु। श्रीरामचन्द्राय विजयोऽस्तु।